कल्पेताम् अग्निश्च मे धर्मश्च मे कश्च मे सूर्यश्च मे प्राणश्च मे श्वमेधश्च मे पृथिवीश्च मे दितिश्च मे दिशिश्च मे द्यौश्च मे शक्वरीरङ्गुलज्योतिषश्च मे यज्ञेन कल्पन्तामृच्च मे सामच मे स्तोमश्च मे यजुश्च मे दीक्षा च मे तपश्च मरुतुश्च मे व्रतञ्च मे होरात्रयोर्वृष्ट्या बृहद्रथन्धरे च मे यज्ञेन कल्पेताम् गर्भाश्च मे वत्साश्च मे त्वगिश्च मे त्वगी च मे तृतीयवाक्च मे तृतीयोही च मे पञ्चाविश्च मे पञ्चावी च मे त्रिवत्सश्च मे त्रिवत्सा च मे तुल्यवाक्च मे तुल्योही च मे पष्टवाक्च मे पष्टोही च ममुक्षा च मे वशा च वर्षवश्च मे वेहश्च मे नड्वाञ्च मे धेनुश्च आयुर्यज्ञेन कल्पताम् प्राणो यज्ञेन कल्पतामपानो यज्ञेन कल्पताम् व्यानो यज्ञेन कल्पताम् चक्षुर्यज्ञेन कल्पताम् दृश्योत्रं यज्ञेन कल्पताम् मनो यज्ञेन कल्पताम् वाक् यज्ञेन कल्पताम् आत्मा यज्ञेन कल्पताम् यज्ञो यज्ञेन कल्पताम् गर्भाश्च मे वत्साश्च मे त्वगिश्च मे त्वगी च मे तृतीयवाक्च मे तृतीयोही च मे पञ्चाविश्च मे पञ्चावी च मे त्रिवत्सश्च मे त्रिवत्सा च मे तुर्यवाक्च मे तुर्योही च मे पष्टवाक्च मे पष्टोही च ममुक्षा च मे वशा च वर्षभश्च मे वेहश्च मे नड्वाञ्च मे धेनुश्च आयुर्यज्ञेन कल्पताम् प्राणो यज्ञेन कल्पतामपानो यज्ञेन कल्पताम् व्यानो यज्ञेन कल्पताम् चक्षुर्यज्ञेन कल्पताम् दृश्योत्रं यज्ञेन कल्पताम् मनो यज्ञेन कल्पताम् वाक् यज्ञेन कल्पताम् आत्मा यज्ञेन कल्पताम् यज्ञो यज्ञेन कल्पताम् एका च मे तिस्रश्च मे पञ्च च मे सप्त च मे नव च मे एकादश च मे त्रयोदश च मे पञ्चदश च मे सप्तदश च मे नवदश च मे एकविंशतिश्च मे त्रयोविंशतिश्च मे पञ्चविंशतिश्च मे सप्तविंशतिश्च मे नवविंशतिश्च मे एकत्रिंशश्च मे त्रयस्त्रिंशश्च मे चतस्रश्च मे अष्टौ च मे द्वादश च मे षोडश च मे विंशतिश्च मे चतुर्विंशतिश्च मे अष्टाविंशतिश्च मे द्वात्रिंशश्च मे षट्त्रिंशश्च मे चत्वारिंशश्च मे चतुश्चत्वारिंशश्च मे अष्टाचत्वारिंशश्च मे वाजश्च प्रसवश्चाभिषश्च क्रतुश्च शुभश्च मूर्धारव्यश्रियश्चान्त्यायनश्चान्त्यश्च भुवनश्च भुवनश्चाधिपतिश्च इदा देवहोर्मनुर्यज्ञनेर्बृहस्पतिरुक्था मदानि सपुंसद्विश्वे देवाः सोक्तवाचः पृथिवीमातर्मामाहि पुंसीर्मधुमनिष्ये मधुजनिष्ये मधुपक्ष्यामि मधुपतिष्यामि मधुपतीं देवेभ्यो वाचमुद्राशपुंसुश्रूषेण्याम् मनुष्येभ्यस्तं वा देवा अवन्तु शोभानि पितरोऽनुमदन्तु ॐ शान्ति शान्ति शान्तिः ॐ अज्ञाविष्णो सदोषसेवा बद्धन्तु वाङ्गिरः धुम्नैर्वादेभिरागतम् वादश्च मे प्रसवश्च मे प्रयतिश्च मे प्रसितिश्च मे धीतिश्च मे क्रतुश्च मे स्वरश्च मे श्लोकश्च मे श्रावश्च मे श्रुतिश्च मे बृहस्पतिश्च मे इन्द्रश्च मे विक्रश्च मे इन्द्रश्च मे वरुणश्च मे इन्द्रश्च मे त्वष्टा च मे इन्द्रश्च मे धाता च मे इन्द्रश्च मे विष्णुश्च मे इन्द्रश्च मे श्विनो च मे इन्द्रश्च मे मरुतश्च मे इन्द्रश्च मे विश्वे च मे देवा इन्द्रश्च मे पृथिवी च मे इन्द्रश्च मे अन्तरिक्षं च मे इन्द्रश्च मे द्यौश्च मे इन्द्रश्च मे दिशश्च मे इन्द्रश्च मे मूर्धा च मे इन्द्रश्च मे प्रजापतिश्च मे इन्द्रश्च मे अगुंसुश्च मे रश्मिश्च मे दाभ्यश्च मेऽधिपतिश्च मवुपागुंसुश्च मे
रामश्चम ऐन्द्रवादवश्च मे मैत्रावरुणश्च म आश्विनश्च मे प्रतिप्रस्थानश्च मे शुक्रश्च मे मन्थि च म आग्रयणश्च मे वैश्वदेवश्च मे ध्रुवश्च मे वैश्वानरश्च मरुतग्रहाश्च मे दिग्राह्याश्च म ऐन्द्राग्निश्च मे वैश्वदेवश्च मे मरुत्वतीयाश्च मे माहेन्द्रश्च म आदित्यश्च मे सावित्रश्च मे सारस्वतश्च मे पूष्णश्च मे पार्थिवतश्च मे हार्योजनश्च मे इन्द्रश्च मे बर्हिश्च मे वेदिश्च मे धिष्णियाश्च मे सुतश्च मे चमसाश्च मे ग्रावाणश्च मे स्वरवश्च वरवाश्च मे ऋषवने च मे द्रोणकलशश्च मे वायव्यानि च मे भूतभृच्च म आधवनीयश्च म आग्नीध्रं च मे हविर्धानं च मे गृहाश्च मे सदश्च मे पुरोडाशाश्च मे पचताश्च मे बभ्रश्च मे सुगागारश्च मे अग्निश्च मे घर्मश्च मे अर्कश्च मे सूर्यश्च मे प्राणश्च मे श्वमेधश्च मे पृथिवीश्च मे दिदिश्च मे दितिश्च मे द्यौश्च मे शक्वरीरङ्कुलयोदिशश्च मे यज्ञेन कल्पन्तामृच्च मे सामश्च मे सोमश्च मे यजुश्च मे दीक्षा च मे तपश्च मरुतश्च मे व्रतं च मे होरात्रयोर्वृष्ट्या बृहद्रथन्धरे च मे यज्ञेन कल्पेताम् अग्निश्च मे घर्मश्च मे अर्कश्च मे सूर्यश्च मे प्राणश्च मे श्वमेधश्च मे पृथिवीश्च मे दितिश्च मे दिशिश्च मे द्यौश्च मे शक्वरीरङ्कुलयोदिशश्च मे यज्ञेन कल्पन्तामृच्च मे सामश्च मे स्तोमश्च मे यजुश्च मे दीक्षा च मे तपश्च मरुतश्च मे व्रतं च मे होरात्रयोर्वृष्ट्या बृहद्रथन्धरे च मे यज्ञेन कल्पेताम् गर्भाश्च मे वत्साश्च मे त्रिविश्च मे त्रिवी च मे दित्यवाक्च मे दित्योही च मे पञ्चाविश्च मे पञ्चावी च मे त्रिवत्सश्च मे त्रिवत्सा च मे तुर्यवाक्च मे तुर्योही च मे पष्टवाक्च मे पष्टोही च म मुक्षा च मे वशा च वर्षभश्च मे वेहश्च मे नड्वाञ्च मे धेनुश्च म आयुर्यज्ञेन कल्पताम् प्राणो यज्ञेन कल्पतामपानो यज्ञेन कल्पताम् व्यानो यज्ञेन कल्पताम् चक्षुर्यज्ञेन कल्पताम् दृश्योत्रं यज्ञेन कल्पताम् मनो यज्ञेन कल्पताम् वाक् यज्ञेन कल्पताम् आत्मा यज्ञेन कल्पताम् यज्ञो यज्ञेन कल्पताम् गर्भाश्च मे वत्साश्च मे त्रिविश्च मे त्वरी च मे दित्यवाक्च मे दित्योही च मे पञ्चाविश्च मे पञ्चावी च मे त्रिवत्सश्च मे त्रिवत्सा च मे तुर्यवाक्च मे तुर्योही च मे पष्टवाक्च मे पष्टोही च म मुक्षा च मे वशा च वर्षभश्च मे वेहश्च मे नड्वाञ्च मे धेनुश्च म आयुर्यज्ञेन कल्पताम् प्राणो यज्ञेन कल्पतामपानो यज्ञेन कल्पताम् व्यानो यज्ञेन कल्पताम् चक्षुर्यज्ञेन कल्पताम् दृश्योत्रं यज्ञेन कल्पताम् मनो यज्ञेन कल्पताम् वाक् यज्ञेन कल्पताम् आत्मा यज्ञेन कल्पताम् यज्ञो यज्ञेन कल्पताम् एका च मे तिस्रश्च मे पञ्च च मे सप्त च मे नव च म एकादश च मे त्रयोदश च मे पञ्चदश च मे सप्तदश च मे नवदश च म एकविंशतिश्च मे त्रयोविंशतिश्च मे पञ्चविंशतिश्च मे सप्तविंशतिश्च मे नवविंशतिश्च म एकत्रिंशश्च मे त्रयस्त्रिंशश्च मे चतस्रश्च मे अष्टौ च मे द्वादश च मे षोडश च मे विंशतिश्च मे चतुर्विंशतिश्च मे अष्टाविंशतिश्च मे द्वात्रिंशश्च मे षट्त्रिंशश्च मे चत्वारिंशश्च मे चतुश्चत्वारिंशश्च मे अष्टाचत्वारिंशश्च मे वाजश्च प्रसवश्चाभिषश्च क्रतुश्च शुभश्च मूर्धारव्यश्रियश्चान्त्यायनश्चान्त्यश्च भुवनश्च भुवनश्चाधिपतिश्च निरादेवहोर्मनुर्यज्ञनेर्बृहस्पतिरुक्था मदानि सकुंसि सद्विश्वे देवाः सोक्तवाचः पृथिवीमातर्मामाहि पुंसीर्मधुमनिष्ये मधुजनिष्ये मधुपक्ष्यामि मधुपतिष्यामि मधुपतीं देवेभ्यो वाचमुद्रासकुंसुश्रूषेण्याम् मनुष्येभ्यस्तं वा देवा अवन्तु शोभानि विकरोऽनुमदन्तु। ॐ शान्ति शान्ति शान्ति।
मे तिथिश्च मे तिथिश्च मे द्यौश्च मे षट्परीरङ्गुलज्योतिषश्च मे यज्ञेन कल्पन्तामृच्च मे सामच मे स्तोमश्च मे यजुश्च मे दीक्षा च मे तपश्च मरुतुश्च मे व्रतञ्च मे होरात्रयोर्भिष्ट्या बृहद्रथन्तरे च मे यज्ञेन कल्पेताम् गर्भाश्च मे वत्साश्च मे त्रिविश्च मे त्रिवी च मे दित्यवाक्च मे दित्योही च मे पञ्चाविश्च मे पञ्चावी च मे त्रिवत्सश्च मे त्रिवत्सा च मे तुल्यवाक्च मे तुल्योही च मे पष्टवाक्च मे पष्टोही च ममुक्षा च मे वशा च वर्षवश्च मे वेहश्च मे नड्वाञ्च मे धेनुश्च